निधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् एष यज्ञं पशून्वपति यः योऽग्निम् अग्निमुद्वासयते पञ्चकपालः उद्वासयत इत्युद्वासयते पञ्चकपालः पुरोडाशः पञ्चकपाल इति पञ्चकपालः पुरोडाशो भवति पान्तः पान्तो यज्ञः पान्ताः पशवः यज्ञमेव पशूनव अवरुन्धे वीरः वै वीरहेति वीरः एषः एष देवानां यः योऽग्निम् अग्निमुद्वासयते उद्वासयत इत्युद्वासयते न वै एतस्य ब्राह्मणा ऋतायवः पुरा ऋतायव इत्युतायवः अन्नमक्षन् पङ्क्त्यो याज्यानुभाक्या भवन्ति याज्यानुभाक्या इति याज्या अनुभाक्याः भवन्ति पान्तः पान्तो यज्ञः पान्तः पुरुषो देवानेव वीरम् निरवदायेतिनिः अवदाय अग्निम् पुनरा आधत्ते शताक्षरा भवन्ति शताक्षरा इति शत अक्षराः भवन्ति शतायुः पुरुषः शतायुरिति शत आयुः पुरुषः शतेन्द्रियः आयुषी शतेन्द्रिय इति शत इन्द्रियः आयुष्येव इन्द्रिये प्रतिष्ठति यत् यद्वै वा अग्निराहितः आहितो न आहित इत्याहितः रध्यते ध्यायो भागधेयम् निकामयमानः भागधेयमिति भागधेयम् निकामयमानो यत् निकामयमान इति निकामयमानः यदा ज्ञेयम् सर्वम् भवति सैव एवास्य
अस्यर्धिः कृद्धिः सं वै वा एतस्य गृहे वाक्सृज्यते यः अग्निमुद्वासयते सः उद्वासयत इत्युते वासयते स वाचगुं सगुं सृष्टा यजमानः सगुं सृष्टामिति संसृष्टा यजमान ईश्वरः ईश्वरो नो पराभवितोर्विभक्तयः पराभवितोरिति पराभवितोः विभक्तयो भवन्ति विभक्तय इति विभक्तयः भवन्ति वाचः वाचो विधृत्यै यजमानस्य विधृत्या इति विधृत्यैः यजमानस्यापराभावाय अपराभावाय विभक्तिम् अपराभावायेत्यपराभावाय विभक्तिम् करोति विभक्तिमिति विभक्तिम् करोति ब्रह्मैव हेव तदकः उपागुंसु यजति उपागिष्वित्युपागुंसु यजति यथा वामम् वसु विविधानः विविधानो गूहति तादृगेव एव तदग्निम् प्रति सृष्टकृतन्निः सृष्टकृतमिति सृष्टकृतम् निराह आह यथा वामम् वसु विविधानः प्रकाशम् जिगमिषति प्रकाशमिति प्रकाशम् जिगमिषति तादृगेव एव तद्विभक्तिमुक्त्वा विभक्तिमिति विभक्तिम् उक्त्वा प्रयाजेन वषटे प्रयाजेनेति प्रयाजेन वषट्करोति आयतनादेव आयतनादित्यायतनात् एव नैति यजमानः यजमानो वै पुरोडाशः पशव एते आहुति इत्येते आहुतीयते आहुतीत्याहुतिः यदभितः पुरोडाशमेते एते आहुति एते इत्येते आहुति जुहोति आहुति इत्याहुतिः जुहोति यजमानमेव एवोभयतः उभयतः पशुभिः पशुभिरिति पशुभिः परिगृह्णाति कृतयजुः संभृतसंभारः कृतयजुरिति कृतयजुः संभृतसंभार इति संभृतसंभारः इत्याहुः आहुर्न संभृत्याः संभाराः संभृत्या इति संभृत्याः संभारान
संभारा इति संभाराः न यजुः यजः कर्तव्यम् कर्तव्यमिति इत्यथो अथो खलु अथो इत्यथो खलु संभृत्याः संभृत्या एव संभृत्या इति संभृत्याः एव संभाराः संभारा कर्तव्यम् संभारा इति संभाराः कर्तव्यं यजुः यजुर्यज्ञस्य यज्ञस्य समृद्ध्यै समृद्ध्यै पुनर्निष्कृतः समृद्ध्या इति समृद्ध्यैः पुनर्निष्कृतो रथः पुनर्निष्कृत इति पुनः निष्कृतः रथो दक्षिणा दक्षिणा पुनरुत्स्यूतम् पुनरुत्स्यूतम् वासः पुनरुत्स्यूतमिति पुनः उत्स्यूतम् वासः पुनरुत्सृष्टः पुनरुत्सृष्टो नड्वान् पुनरुत्सृष्ट इति पुनः उत्सृष्टः अनड्वान् पुनराधेयस्य पुनराधेयस्य समृद्ध्यै पुनराधेयस्येति पुनः आधेयस्य समृद्ध्यै सप्त समृद्ध्या इति समृद्ध्यैः सप्त ते अग्नेः अग्ने समिधः समिधः सप्त समिध इति संविधः सप्त जिह्वाः जिह्वा इति इत्यग्निहोत्रम् अग्निहोत्रम् जुहोति अग्निहोत्रमित्यग्निहोत्रम् जुहोति यत्र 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 यत्रैव यत्र यत्रेति यत्र यत्र एवास्य अस्य न्यक्तम् न्यक्तम् ततः न्यक्तमिति निक्तम् तत एवैनम् एनमव अवरुन्धे रुन्धे वीरः वीरः वै वीरहेति वीरः वा एषः एष देवानाम् देवानाय्यः योऽग्निम् अग्निमुद्वासयते उद्वासयते तस्य उद्वासयत इत्युते वासयते तस्य वरुणः वरुण एवर्णयात् ऋणयादाग्निवारुणम् ऋणयादितृणायात् आग्निवारुणमेकादशकपालम् आग्निवारुणमित्याग्निवारुणम् एकादशकपालमनो एकादशकपालमित्येकादशकपालम् अनुनिः निर्वपेत् वपेद्यम् यञ्च चैव एव हन्ति हन्ति यः यश्च चास्य अस्य ऋणयात् ऋणयात्तौ ऋणयादितृणयात् तौ भागधेयेन भागधेयेन प्रीणाति भागधेयेनेति भागधेयेन प्रीणाति नार्तिम् आर्तिमा आर्च्छति पृच्छति यजमानः यजमान इति यजमानः भूमिर्भूम्ना भूम्नाद्योः द्योर्वरिणा वरिणान्तरिक्षम् अन्तरिक्षम् महित्वा महित्वेति महित्वा उपस्थेते उपस्थयत्युपस्थेः ते देवी देव्यजिते अयितेऽग्निम् अग्निमन्नादम् अन्नादमन्नाद्याय अन्नादमित्यन्नादम् अन्नाद्याय अन्नाद्यायेत्यन्न अद्याय आदधे
दध इति दधे आयम् गौः गौः पृश्निः पृश्निरक्रमेत् अक्रमेदसनत् असनन्मातरम् मातरम् पुनः पुनरिति पुनः पितरम् च प्रयन् सुवः सुयन्निति प्रयन् सुवरिति सुवः त्रिपुंशद्धाम धाम विराजति राजति वाक्पतङ्गाय पतङ्गाय शिश्रिये शिश्रिय इति शिश्रिये प्रत्यस्य अस्य महद्युभिः द्युभिरिद्युभिः अस्य प्राणादपानति प्राणादिति प्राणाद् अपानत्यन्तः अपानतीत्यपानति अन्तश्चरति चरति रोचना रोचनेति रोचना व्यक्ष्यते आख्यन्महिषः महिषः सुवः सुभरिति सुवः यत्त्वा क्रुद्धः क्रुद्धः परोवपमन्युना परोवपेति परा उवप मन्युना यदवर्त्या अवर्त्येत्यवर्त्या सुकल्पमग्ने सुकल्पमिति सुकल्पम् अग्ने तत्तव तव पुनः पुनस्त्वा उद्दीपयामसि दीपयामसीति दीपयामसि यत्ते ते मन्युपरोक्तस्य पृथिवीम् मन्युपरोक्तस्येति मन्योपरोक्तस्य पृथिवीमनो अनुदध्वसे दध्वस इति दध्वसे आदित्या विश्वे विश्वे तद्देवाः देवा वसवः वसवश्च समाभरन्निति समाभरन् मनो ज्योतिः ज्योतिर्दुषतामाज्यम् आज्यम् विच्छिन्नम् यज्ञम् विच्छिन्नमिति विच्छिन्नम् यज्ञगुंसम् समिमम् इमम् दधातु दधात्विति दधातु बृहस्पतिस्तनुतामिमम् इमन्नः नो विश्वे देवाः देवा इह मादयन्तामिति मादयन्ताम् सप्तते ते अग्ने समिधः सप्त समिध इति समिधः सप्त जिह्वाः सप्त ऋषयः सप्त धाम प्रियाणीति प्रियाणि सप्त होत्राः सप्तधा सप्तथेति सप्तधा त्वा यजन्ति सप्त योनिरा आपृणस्व घृतेनेति घृतेन पुनरूर्जानि निवर्तस्व पुनरग्ने इषायुषा आयुषेत्यायुषा पुनर्नः पाहि विश्वदः इति विश्वदः सह रय्यानि
अग्ने पिन्वस्व पिन्वस्व धारया धारयेति धारया विश्वप्स्रिया विश्वतः विश्वप्स्रियेति विश्वप्स्रिया विश्वतस्परि परेति परि लेकः सलेकः सलेकः सुलेकः सलेक इति सलेकः सुलेकस्ते सुलेक इति सुलेकः तेनः न आदित्याः आदित्या आज्यम् आज्यम् जुषाणाः जुषाणा वियन्तो वियन्तु केतः केतः सकेतः सकेतः सुकेतः सकेत इति सकेतः सुकेतस्ते सुकेत इति सुकेतः तेनः न आदित्याः आदित्या आज्यम् आज्यम् जुषाणाः जुषाणा वियन्तो वियन्तो विवस्वान् विवस्वागुम् अदितिः अदितिर्देवज्योतिः देवज्योतिस्ते देवज्योतिरिति देवज्योतिः तेनः न आदित्याः आदित्या आज्यम् आज्यम् जुषाणाः जुषाणा वियन्तो वियन्त्विति वियन्तो भूमिर्भूम्ना भूम्ना द्योर्वरिणा वरिणेति इत्याह आशिषाः आशिषैव आशिषेत्याशिषाः एवैनम् एनमा आधत्ते धत्ते सर्वाः सर्पा वै जीर्यन्तः जीर्यन्तो मन्यन्त अमन्यन्त सः स एतम् एतम् कसर्णीरः कसर्णीरः काद्रवेयः काद्रवेयो मन्त्रम् मन्त्रमपश्यत् अपश्यत्ततः ततो वै ते जीर्णाः जीर्णास्तनोः तनोरव अपाघ्नत अघ्नत सर्पराज्ञियाः सर्पराज्ञिया ऋद्भिः सर्पराज्ञिया इति सर्पराज्ञियाः ऋद्भिर्गार्हपत्यम् ऋद्भिरिद्भिर्गेभिः गार्हपत्यमा गार्हपत्यमिति गार्हपत्यम् आदधाति दधाति पुनर्नवम् पुनर्नवमेव पुनर्नवमिति पुनः नवम् एवैनम् केनमजरम् अजरम् कृत्वा कृत्वा धत्ते आधत्ते धत्तेऽथो अथो पूतम् अथो इत्यथो पूतमेव एव पृथिवीम् पृथिवीमन्नाद्यम् अन्नाद्यन्न अन्नाद्यमित्यन्न अद्यम् नोप उपानमते अनमत्सा सैनम् एतम् मन्त्रम् मन्त्रमपश्यत् अपश्यत्ततः ततो वै तामन्नाद्यम् अन्नाद्यमुप अन्नाद्यमित्यन्न अद्यम् उपानमते अनमद्यते यत्सर्पराज्ञियाः सर्पराज्ञिया ऋद्भिः सर्पराज्ञिया इति सर्पराज्ञियाः ऋग्भिर्गार्हपत्यम् ऋग्भिरित्रिगेभिः गार्हपत्यमादधाति गार्हपत्यमिति गार्हपत्यम् आदधात्यन्नाद्यस्य आदधातीत्यादधाति अन्नाद्यस्यावरुध्यै
अन्नाद्यस्येत्यन्न अद्यस्य अवरुद्ध्या अथो अवरुद्ध्या इत्यवरुद्धेः अथो अस्याम् अथो इत्यथो अस्यामेव एवैनम् एनं प्रतिष्ठितम् प्रतिष्ठितमा प्रतिष्ठितमिति प्रतिष्ठितम् आधत्ते धत्ते यत् यत्त्वा क्रुद्धः क्रुद्धः परोपपेति परोपपेति परा उप इत्याह आहाव अपनुते नुत एवास्मै अस्मै तत् तत्पुनः पुनस्त्वा त्वोत् उद्दीपयामसि दीपयामसीति इत्याह आहसन् समिन्धे इन्ध एवैनम् येनै यत् यत्ते ते मन्युपरोक्तस्य मन्युपरोक्तस्येति मन्युपरोक्तस्येति मन्युपरोक्तस्य इत्याह आह देवताभिः देवताभिरेव एवैनम् येन गुंसम् संभरति भरति विवै वा एतस्य एतस्य यज्ञः यज्ञश्चिद्यते छिद्यते यः यो अग्निम् अग्निमुद्वासयते उद्वासयते बृहस्पतिवर्या उद्वासयत इत्युते आसयते बृहस्पतिवर्त्यर्च बृहस्पतिवर्त्येति बृहस्पतिवर्त्याः ऋचोप उपतिष्ठते तिष्ठते ब्रह्म ब्रह्म वै देवानाम् बृहस्पतिः बृहस्पतिर्ब्रह्मणा ब्रह्मणैव एव यज्ञम् यज्ञगुंसम् सन्दधाति दधाति विच्छिन्नम् विच्छिन्नै यज्ञम् विच्छिन्नमिति विच्छिन्नम् यज्ञगुंसम् समिमम् इमम् दधातु दधात्विति इत्याह आह सन्तत्यै सन्तत्यै विश्वे सन्तत्या इति सन्तत्यै विश्वे देवाः देवा इह मादयन्तामिति इत्याह आह सन्तत्या सन्तत्यैव सन्तत्येति सन्तत्या एव यज्ञम् यज्ञम् देवेभ्यः देवेभ्यो नो अनुदिशति दिशति सप्त सप्तते ते अग्ने समिधः समिधः सप्त समिध इति संविधः सप्त जिह्वाः जिह्वा इति इत्याह आह सप्त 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 वै सप्त सप्तेति सप्त सप्त वै सप्तधा सप्तधाग्नेः सप्तथेति सप्तधा अग्नेः प्रियाः प्रियास्तनुवः तनुवस्ताः ता देव एवाव अवरुन्धे रुन्धे पुनः पुनरूर्जा ऊर्जा सह रय्या रय्येति इत्यभिदः अभिदः पुरोडाशम् पुरोडाशमाहुति आहुति जुहोति आहुति इत्याहुति जुहोति यजमानम् यजमानमेव एवोर्जा ऊर्जा च रय्या च चोभयतः उभयतः परिगृह्णाति
गृह्णात्यादित्याः आदित्या वै वा अस्मात् अस्माल्लोकात् लोकादमुम् अमुल्लोकम् लोकमायन् आयन्ते ते मुष्मिन् अमुष्मिन् लोके लोके यदृश्यन् अदृश्यन्ते इमम् इमम् लोकम् लोकम् पुनः पुनरभ्यवेत्य अभ्यवेत्याग्निम् अभ्यवेत्येत्यभिः अवेत्य अग्निमाधाय आधायैतान् आधायेत्याधाय एतान् होमान् होमान् जुहवुः अजुहवस्ते आध्रुवन् आध्रुवन्ते ते सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुमहाकम् लोकमायन् आयनयः यः पराचीनम् पराचीनम् पुनराधेयात् पुनराधेयादग्निम् पुनराधेयादिति पुनः आधेयात् अग्निमादधीत आदधीत सः आदधीतेत्यादधीत स एतान् एतान् होमान् होमान् जुहुयात् जुहुयाद्याम् यामेव एवादित्याः आदित्या ऋद्धिम् ऋद्धिमार्धवन् आर्धवन्ताम् तामेव एवर्धोति ऋद्धोतीत्यर्धोति उपप्रयन्तो अध्वरम् उपप्रयन्त इत्युपप्रयन्तः अध्वरम् मन्त्रम् मन्त्रम् वोचेम वोचेमाग्नये अग्नय इत्यग्नये आरे अस्मे अस्मे च अस्मे इत्यस्मे च शृण्वते शृण्वत इति शृण्वते अस्य प्रत्नाम् प्रत्नामनु अनुद्युतम् द्युतगम् शुक्रम् शुक्रम् दुदुह्रे दुदुह्रे अक्रयः अक्रय इत्यक्रयः पयः सहस्रसाम् सहस्रसाम् ऋषिम् सहस्रसामिति सहस्रसाम् ऋषिमित्यृषिम् अग्निर्मूर्धा मूर्धा दिवः दिवः ककुत् ककुत्पतिः पतिः पृथिव्याः पृथिव्या अयम् अयमित्ययम् अपागुम् रेतागुंसि रेतागुंसि जिन्वति जिन्वतीति जिन्वति अयमिह इह प्रथमः प्रथमो धायि धायि धातृभिः धातृभिर्होता धातृभिरिति धातृभिः होता यज्येष्ठः यज्येष्ठो अध्वरेषु अध्वरेष्वीड्यः ईड्य इतीड्यः यमप्रवाणः अप्रवाणो भृगवः भृगवो विरुरुचुः विरुरुचुर्वनेषु विरुरुचुरिति विरुरुचुः वनेषु चित्रम् चित्रम् विभुवम् विभुवम् विषे विषे विभुवमिति विभुवम् विषे विष इति विषे विषे उभावा इन्द्राग्निः इन्द्राग्नि आहुवध्यै इन्द्राग्निः इन्द्र अग्निः आहुवध्या उभा उभा राधसः राधसः सह सह मादयध्यै मादयध्या इति मादयध्यै उभा दातारौ दातारा दिशाम् दिशागुम् रयेणाम् रयेणामुभा उभा वाजस्य वाजस्य सातये सातये हुवे
हुवेवाः वामिति वा हयन्ते ये योनिः योनिर्ऋत्वियः ऋत्वियो यतः यतो जातः जातो अरोचथाः अरोचथा इत्यरोचथाः तञ्जानन् जानन्नग्ने अग्न आरोह रोहाथ अथानः नो वर्धय वर्धया रयिम् रयिमिति रयिम् अग्न आयोगुंषि आयोगुंषि पवसे पवस आसुव सुवोर्जम् ऊर्जमिषम् इषम् च नः न इति नः आरे बाधस्व बाधस्व दुच्छुना दुच्छुनामिति दुच्छुना अग्ने पवस्व पवस्व स्वपाः स्वपा अस्मे स्वपाविति सो अपाः अस्मे वर्चः अस्मे इत्यस्मे वर्चः सुवीर्यम् सुवीर्यमिति सुवीर्यम् तथत्पोषम् पोषगुम् रयिम् रयिम् मयि मयीति मयि अग्ने पावक पावक रोचिषा रोचिषा मन्द्रया मन्द्रया देव देव जिह्वया जिह्वयेति जिह्वया आदेवान् देवान् वक्षि वक्षि यक्षि यक्षि च चेति च सरः नः पावक पावक दीदिवः दीदिवोऽग्ने अग्ने देवान् देवागुम् इह इह आवह महेदिवः उपयज्ञम् यज्ञगुम् हविः हविश्च नः न इति नः अग्निः शुचिव्रततमः शुचिव्रततमः शुचिः शुचिव्रततमः इति शुचिव्रततमः शुचिर्विप्रः विप्रः शुचिः शुचिः कविः कविरिति कविः शुचिरोचते रोचत आहुतः आहुत इत्याहुतः उदग्ने अग्ने शुचयः शुचयस्तव तव शुक्राः शुक्राभ्राजन्तः भ्राजन्त ईरते ईरत इजीरते तव ज्योतिगुंषि ज्योतिगस्यर्चयः अर्चय इत्यर्चयः आयुर्दा अग्ने आयुर्दा इत्यायुः दाः अग्नेसि अस्यायुः आयुर्मे मे देहि देहि वर्चोदाः वर्चोदा अग्ने वर्चोदा इति वर्चः दाः अग्नेसि असि वर्चः वर्चो मे मे देहि देहि तनूपाः तनूपा अग्ने तनूपा इति तनूपाः अग्नेसि असि तनुवम् तनुवम् मे मे पाहि पाह्यग्ने अग्ने यते यन्मे मे तनुवाः तनुवा ऊनम् ऊनम् दते तन्मे महा आपृण चित्रावसो चित्रावसो स्वस्ति चित्रावसो इति चित्रावसो स्वस्ति ते पारम् पारमशीय अशीयेन्धानाः इन्धानास्त्वा त्वा शतगुम् हिमाः हिमाद्युमन्तः द्युमन्तः द्युमन्त इति द्युमन्तः समिधीमहि धीमहि वयस्वन्तः वयस्वन्तो वयस्कृतम् वयस्कृत यशस्वन्तः वयस्कृतमिति वयः कृतम् यशस्वन्तो यशस्कृतम्
यशस्कृतकं सुवीरासः यशस्कृतमिति यशः कृतम् सुवीरासो अदाभ्यम् सुवीरास इति सुवीरासः अदाभ्यमित्यदाभ्यम् अग्ने सपत्नदम्भनम् सपत्नदम्भनम् परिशिष्टे सपत्नदम्भनमिति सपत्नदम्भनम् परिशिष्टे अधिनागे नाग इति नागे सान्त्वाम् त्वमग्ने अग्ने सूर्यस्य वर्चसा गथाः अगथाः समृषीणाम् ऋषीणागस्तुतेन संप्रियेण धाम्ना धाम्नेति धाम्ना त्वमग्ने अग्ने सूर्यवर्चा असि सूर्यवर्चा इति सूर्यवर्चाः असि मामायुषा आयुषा वर्चसा प्रजया सृज प्रजयेति प्रजया सृजेति सृज अस्त्वग्नये नमः पृथिव्यै नमवोषधेभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि शान्तिः रावृणीमहे गातुं यज्ञपतये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः श्रियकान्ताय कल्याणनिधये